दैवी स्वस्तिरस्त्रः स्वस्तिर्मार्गसेव्यः ऊर्ध्वनिगाद्वेषजं शम्नास्तु दिवसे शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यवोदमदैशवे नमः नमस्ते हस्तधर्मणे बाहुभ्यां ते नमः व्याधिविश्वदमाश्वभूतिर्नोः शिवा सर्व्याय नमते नमोग्रमणय यतेन्द्रशिवातमो घोरावपासनिः तैनाः सर्वा शन्तमया कृष्णतां चिकाशिः यां संकृष्णतस्ते वर्षस्वे शिवाङ्गिरतां गुरुवायुं पुरुषान्विदो शिवेन च सात्वविसात्सवदांसिः विधान सर्वं जगदे क्षेमं समनासतो अद्य उचालिकाः प्रथमो दैविषुः ऐवित सर्वाः धर्मः सर्वाः यथेतुनान्यः असव्यात्मकं समङ्गलः योचेमां रुद्रावतो दीक्षु श्रिता सहस्रशवेशां एणीजे असव्यवसर्पतिनीलग्रीवो विलोहितः उदयं गोपालकृष्णदेव्यः उदयं विश्वाभूतानि सदृष्टामयात्नां नमोऽस्तु नीलग्रीवाय सहस्राक्षाय पुरुषे अतो युष्वार्यस्मिन् दैवीदं नमस्ते स्वायुधाय दाताय विष्णवे उभाभ्यां तते नमो बाहुभ्यां गौधन्वने अर्थे नमः इत्यस्मान् वृत्तविश्वतः अतो युष्वार्यस्मिन् दैवीदं नमस्ते स्वायुधाय दाताय विष्णवे उभाभ्यां तते नमो बाहुभ्यां गौधन्वने अर्थे नमः इत्यस्मान् वृत्तविश्वतः अतो युष्वार्यस्मिन् दैवीदं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय प्रान्तकाय त्रिकाग्निकालाय कालाग्ने रुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय नमः श्रीमन्महादेवाय नमो नमः नमो हिरण्यवाहवे सेनान्ये दिशन्तपतये नमो नमो वृक्षेभ्योर्केशोर्गोविन्दविष्टानां पतये नमो नमः नमो भवतीत्यजगतां पतये नमो नमोद्राय सविनक्षत्राणां पतये नमो नमो रोहितास्पते वृक्षाणां पतये नमो नमः रोहितास्पते वृक्षाणां पतये नमो नमो मन्त्रिणेवजाय वृक्षाणां पतये नमो नमः नमो भवस्ये जगतां पतये नमो नमः